ह्रीं क्लीं चामुण्डायै विचे। ॐ ह्रां क्लीं क्लीं सः ज्वालाय ज्वालाय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विचे ज्वल हं सां लां छां फट् स्वाहा इति मन्त्रः। ॐ नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिने नमः। कैटवहारिण्यै नमस्ते महिषार्दिनि नमस्ते शुम्भहन्त्रै च निशुम्भासुरघातिनि जाग्रतहि महादेवीं जपसिद्धिं कुरुष्व मे। ऐंकारि सृष्टिरूपायै ह्रीङ्कारि प्रतिपादिकां क्लीङ्कारि कामरूपिणै बीजरूपै नमस्तुते। चामुण्डा चण्डघातिं च ऐङ्कारि वरदायिनी विजे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं धूर्जते वह्निः मां क्लीं भूं जगदीश्वरी क्रां क्रीं क्रूं कालिका देवी सां सीं सूं मे शुभं कुरु। ॐ ह्रौं अहङ्काररूपिणै जं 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 जम्भनादिनी ह्रां ह्रीं ह्रौं भैरवी भद्री भवानी ते नमो नमः। आं तां यां तां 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 यां शां ह्रीं धूं ऐं ह्रीं हां शां धियायं धियायं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां क्लीं पूं पार्वती पूर्णः कां क्लीं क्रूं केसरीं तथा सां सीं सूं सप्तासतिर्भ्यः मन्त्रसिद्धिं कुरुष्व मे। स्तोत्रमन्त्रजागर्तिहेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जितया देवीं हिनां सप्तसतीं पठेत् तस्य जायते सिद्धिं परं मे रोदनं यथा। इति श्रीरुद्रयावले गौरीतन्त्रे शिवपार्वती संवादे कुञ्जिका स्तोत्र। सर्वस्वर्ग सर्वश्री सर्वशक्ति समान्विते भयवस्त्रायिनो।